नमस्कारः। मणिका संस्कृत अभ्यासपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं 14 अभ्यासस्य प्रथमं भागं पठामः। अस्मिन् अभ्यासे वयम् अपादानकारकम् अथवा पञ्चमीं विभक्तिं पठिष्यामः। चित्रं पश्यन्तु। पत्राणि पतन्ति। पत्राणि कुतः पतन्ति? पत्राणि वृक्षात् पतन्ति। वृक्षात् इति पदे का विभक्तिः अस्ति? अत्र पञ्चमी विभक्तिः अस्ति। किमर्थम् अत्र पञ्चमी विभक्तिः अस्ति? अपादाने पञ्चमी विभक्तिः भवति इति नियमः अस्ति खलु। अतः वृक्षात् इत्यत्र पञ्चमी विभक्तिः अस्ति। अपादानं किं भवति? यस्मात् विश्लेषः भवति तत् अपादानं भवति। विश्लेषः किं भवति? विश्लेषः नाम अपायः, विच्छेदः अथवा पृथक्करणम्। उदाहरणार्थम् इदमेव वाक्यं पश्यन्तु। वृक्षात् पत्राणि पतन्ति। अर्थात् पत्राणि वृक्षात् पृथक् भवन्ति अथवा पत्राणां वृक्षात् विश्लेषः भवति। पत्राणां कस्मात् विश्लेषः भवति? वृक्षात् विश्लेषः भवति। अतः वृक्षः अपादानम् अस्ति। अपादाने पञ्चमी विभक्तिः भवति इति वयं जानीमः। अतः वृक्षात् पत्राणि पतन्ति इति वाक्ये वृक्षात् इति पदे पञ्चमी विभक्तिः अस्ति। अग्रिमं चित्रं पश्यन्तु। चित्रे पर्वतः अस्ति। निर्झरः स्रवति। निर्झरः कुतः स्रवति? पर्वतात् निर्झरः स्रवति। पर्वतात् निर्झरः स्रवति इति वाक्ये किं पदं पञ्चमी विभक्तौ अस्ति? पर्वतात् इति पदं पञ्चमी विभक्तौ अस्ति। किमर्थम् अत्र पञ्चमी विभक्तिः अस्ति? यतः पर्वतः अपादानम् अस्ति। कथं पर्वतः अपादानम् अस्ति? यतः निर्झरस्य पर्वतात् विश्लेषः खलु भवति। यस्मात् विश्लेषः भवति तत् अपादानं भवति इति किल पूर्वम् उक्तम्। अतः एव पर्वतात् इति अपादाने पञ्चमी विभक्तिः अस्ति। तर्हि अधुना एतानि चित्राणि दृष्ट्वा वाक्यानि वदन्तु। चित्रे किं जायमानम् अस्ति? नलात् जलं पतति। अत्र नलः अपादानम् अस्ति। अतः पञ्चमी विभक्तिः अस्ति। अग्रिमं चित्रं पश्यन्तु। अश्वात् सैनिकः पतति। अत्र अश्वः अपादानम् अस्ति। अतः पञ्चमी विभक्तिः अस्ति। आकाशात् जलं पतति। अत्र आकाशः अपादानम् अस्ति। अतः पञ्चमी विभक्तिः अस्ति। अग्रिमं चित्रं पश्यन्तु। एकं गृहम् अस्ति। गृहात् बहिः वाटिका अस्ति। गृहात् बहिः वाटिका अस्ति इति वाक्ये कस्मिन् पदे पञ्चमी विभक्तिः अस्ति? गृहात् इति पदे पञ्चमी विभक्तिः अस्ति। किमर्थम् अत्र पञ्चमी विभक्तिः अस्ति? गृहम् इति अपादानम् अस्ति। अतः पञ्चमी विभक्तिः अस्ति। नैव नैव, गृहम् इति अपादानं नास्ति खलु। कुतः
गृहम् इति अपादानं नास्ति? यतः गृहात् वाटिकायाः विश्लेषः नास्ति खलु? तर्हि कथं गृहात् इति पदे पञ्चमी विभक्तिः अस्ति? गृहात् बहिः वाटिका अस्ति इति वाक्ये पश्यन्तु, किमपि अव्ययम् अस्ति वा? बहिः इति अव्ययम् अस्ति। बहिः इति अव्ययस्य विषये एकः नियमः अस्माभिः सर्वदा स्मर्तव्यः। बहिः इति अव्ययस्य योगे पञ्चमी विभक्तिः भवति। अतः गृहात् बहिः वाटिका अस्ति इति वाक्ये पञ्चमी विभक्तिः अस्ति। चित्रं पश्यन्तु। गृहात् बहिः कः अस्ति? गृहात् बहिः सन्यासी अस्ति। अस्मिन् चित्रे किमस्ति? बिलात् बहिः सर्पः अस्ति। चित्रे के के सन्ति? श्रीरामः, सीता, लक्ष्मणः, हनुमान् च सन्ति। श्रीरामः हनुमतः कृते आशीर्वादं ददाति। हनुमान् श्रीरामात् आशीर्वादं प्राप्नोति। अत्र एकः नियमः मनसि स्थापनीयः। यस्मात् किमपि प्राप्यते तत्र पञ्चमी विभक्तिः भवति। अत्रापि हनुमान् रामात् आशीर्वादं प्राप्नोति। अतः एव रामात् इति पञ्चमी विभक्तिः अस्ति। अधुना अधोलिखितं श्लोकं पठित्वा संवादं पूरयन्तु। श्लोकः अस्ति: विद्या ददाति विनयम्, विनयाद् याति पात्रताम्, पात्रत्वाद् धनमाप्नोति, धनाद् धर्मं ततः सुखम्। अधुना संवादस्य रिक्तस्थानानि पूरणीयानि। पिता पुत्रं पृच्छति: पुत्र, नरः कस्मात् पात्रतां याति? पात्रता कस्मात् आगच्छति इति श्लोके कुत्र उक्तम्? श्लोकं पश्यामः। आम्, विनयाद् याति पात्रताम् इति श्लोके उक्तम् अस्ति। याति अर्थात् प्राप्नोति। तर्हि पुत्रस्य किम् उत्तरं भवेत्? पुत्रः वदति: पितः, नरः विनयात् पात्रतां याति इति। याति अर्थात् प्राप्नोति इति पूर्वम् उक्तं खलु? पात्रतायाः प्राप्तिः कस्मात् भवति? विनयात् भवति। विनयात् प्राप्तिः भवति। अतः एव विनयात् इति पञ्चमी विभक्तिः अस्ति। अधुना पिता पुत्रीं पृच्छति: पुत्री, नरः कस्मात् धनम् आप्नोति? पुत्री श्लोकं दृष्ट्वा वदति: पितः, नरः पात्रत्वात् धनम् आप्नोति। पात्रत्वम् अर्थात् योग्यता, आप्नोति अर्थात् प्राप्नोति। धनस्य प्राप्तिः पात्रत्वात् भवति। अतः एव पात्रत्वात् इति पञ्चमी विभक्तिः अस्ति। अधुना पिता भगिनीं पृच्छति: भगिनी, नरः कस्मात् धर्मकार्यं करोति? भगिनी श्लोकं दृष्ट्वा वदति: भ्रातः, नरः धनात् धर्मकार्यं करोति। धनं धर्मस्य प्राप्तिं कारयति। अतः एव धनात् इति पञ्चमी विभक्तिः अस्ति। इदानीम् अनुजं पृच्छति: अनुजा, धर्माचरणात् नरः किं लभते? अनुजः अपि
श्लोकं दृष्ट्वा वदति यत् अग्रज नरः धर्माचरणात् सुखं लभते। अत्र सुखस्य प्राप्तिः धर्माचरणं कारयति, अतः एव धर्माचरणात् इति पञ्चमी विभक्तिः अस्ति। चित्रं पश्यन्तु, गजः अस्ति, अजः च अस्ति। अजात् गजः बलवान् भवति अथवा गजात् अजः बलवान् भवति? अजात् गजः बलवान् भवति। अजात् गजः किञ्चिदेव बलवान् भवति अथवा अतिशयेन बलवान् भवति? अजात् गजः अतिशयेन बलवान् भवति। अजात् गजः बलवान् भवति इति वाक्ये कस्मिन् पदे पञ्चमी विभक्तिः अस्ति? अजात् इति पदे पञ्चमी विभक्तिः अस्ति। किमर्थम् अत्र पञ्चमी विभक्तिः अस्ति? अस्तु, अत्र पञ्चमी विभक्तिः किमर्थम् अस्ति इति विचारयामः। पश्यन्तु, यस्मात् अतिशयः भवति तस्मिन् अपि पञ्चमी विभक्तिः भवति। अतिशयः नाम अत्यधिकम्। गजः अजापेक्षया अत्यधिकः बलवान् भवति। तर्हि गजे कस्मात् बलस्य अतिशयः अस्ति? गजे अजात् बलस्य अतिशयः अस्ति। अत एव अजात् इति पञ्चमी विभक्तिः अस्ति। अधुना एतं विषयं मनसि स्थापयित्वा अधोलिखितं वार्तालापं पूरयन्तु। कथायाः आरम्भः एवम् अस्ति। एकः मुनिः आसीत्। एकदा सः उटजात् बहिः एकां बालमूषिकाम् अपश्यत्। स ताम् अपालयत्। यदा सा युवतिः सञ्जाता तदा मुनिः अचिन्तयत्, अस्याः विवाहं केनापि बलिष्ठेन सह कारयामि। नूनं सूर्यः एव बलिष्ठः। सः सूर्यम् अपृच्छत्, त्वत् बलवत्तरः कः? अस्मिन् प्रश्ने पञ्चमी विभक्तिः कस्मिन् पदे अस्ति? त्वत् इत्यत्र पञ्चमी विभक्तिः अस्ति। त्वत् इति कस्य शब्दस्य पदम् अस्ति? युष्मद् इति शब्दस्य पञ्चमी विभक्तौ एकवचने त्वत् इति पदं भवति। अत्र तव अपेक्षया कस्य अतिशयः अस्ति इति प्रश्नः अस्ति। अतः एव त्वत् इति पञ्चमी विभक्तेः प्रयोगः कृतः अस्ति। सूर्यः अवदत्, मत्तः मेघः, सः माम् आच्छादयति। रिक्तस्थाने किं पदं भवेत्? बलवत्तरः इति पदं रिक्तस्थाने पूरयामः। मत्तः बलवत्तरः मेघः इति वाक्यं भवति। अर्थात् मम अपेक्षया मेघः अधिकः बलवान् अस्ति। मत्तः बलवत्तरः मेघः इति वाक्ये कस्मिन् पदे पञ्चमी विभक्तिः अस्ति? मत्तः इति पदे पञ्चमी विभक्तिः अस्ति। तर्हि मत्तः इति कस्य शब्दस्य पदं भवति? अस्मद् इति शब्दस्य मत्तः इति भवति। किन्तु अस्मद् शब्दस्य पञ्चमी एकवचने तु मत् इति रूपं भवति खलु। तर्हि मत्तः इति किमस्ति? मत्तः इति अव्ययम् अस्ति। एवं वा, कथम् अव्ययम् अस्ति? पश्यन्तु, एकः प्रत्ययः अस्ति तः इति। यदा एषः तः इति प्रत्ययः केनचित् शब्देन सह योज्यते तदा सः शब्दः अव्ययम् भवति।
पञ्चमी विभक्तेः यः अर्थः भवति तस्मिन्नेव अर्थे एषः तः इति प्रत्ययः अपि भवति। एषः प्रत्ययः शब्दैः सह योजनीयः भवति। यथा राम इति शब्देन सह तः इति योजनेन रामतः इति भवति। रामतः अर्थात् रामात्। एवमेव कृष्ण इति शब्देन सह तः इति योजनेन कृष्णतः इति भवति, अर्थात् कृष्णात्। एवमेव मत् इति शब्देन सह तः इति योजनेन मत्तः इति भवति, अर्थात् मत् मुझसे इति। अतः मत्तः मेघः बलवत्तरः इति अपि वक्तुं शक्नुमः। मत् मेघः बलवत्तरः इत्यपि वक्तुं शक्नुमः। अधुना मुनिः मेघस्य सविधे गच्छति। गत्वा मेघं पृच्छति, बलवत्तरः कः? रिक्तस्थाने त्वत् इति पञ्चमी विभक्तेः पदं पूरयामः। त्वत् बलवत्तरः कः इति प्रश्नः भवति। मेघः अवदत्, वायुः, सः मां वाहयति। रिक्तस्थानयोः किं किं पदं पूरणीयम्? मत् बलवत्तरः इति पदद्वयं पूरयामः। मत् बलवत्तरः वायुः इति वाक्यं भवति। अत्रापि मेघस्य अपेक्षया वायुः अधिकः बलवान् अस्ति। अतः मेघः स्वस्य कृते मत् इति पञ्चमी विभक्तेः प्रयोगं करोति। अधुना मुनिः वायुं पृच्छति, कः? अत्र रिक्तस्थाने त्वत् बलवत्तरः इति पदद्वयं पूरयामः। त्वत् बलवत्तरः कः इति प्रश्नः भवति। वायुः वदति, पर्वतः, सः मम मार्गं रोद्धुं शक्नोति। रिक्तस्थानयोः मत्तः बलवत्तरः इति पदद्वयं पूरयामः। मत्तः बलवत्तरः पर्वतः इति वाक्यं भवति। अत्र पञ्चमी विभक्तेः अर्थे तः इति प्रत्ययस्य उपयोगः कृतः। मत्तः अर्थात् मत्। इदानीं मुनिः पर्वतं पृच्छति, बलवत्तरः कः? रिक्तस्थाने त्वत् इति पदं पूरयामः। त्वत् बलवत्तरः कः इति प्रश्नः भवति। पर्वतः उत्तरं ददाति, मूषकः, सः मम शरीरे बिलं करोति। रिक्तस्थानयोः मध्ये मत् बलवत्तरः इति पदद्वयं पूरयामः। मत् बलवत्तरः मूषकः इति उत्तरं भवति। अत्रापि मूषकः पर्वतस्य अपेक्षया अधिकः बलवान् अस्ति। अतः पर्वतः स्वस्य कृते मत् इति पञ्चमी विभक्तेः प्रयोगं करोति। मुनिः अन्ते मूषकम् उपसृत्य कथयति, हे मूषक, त्वत् ऋते न कोऽपि योग्यतरः वरः। अस्मिन् वाक्ये त्वत् इति पञ्चमी विभक्तिः अस्ति। वाक्ये एकम् अव्ययम् अस्ति, ऋते इति, यस्य च अर्थः भवति विना इति। ऋते इति अव्ययस्य योगे अपि पञ्चमी विभक्तिः भवति। अतः एव वाक्ये त्वत् ऋते इति पञ्चमी विभक्तेः प्रयोगः कृतः अस्ति। सर्वान्ते मुनिः मूषकं वदति, अतः येनां पुत्रीवत् पालितां
उद्वः। रिक्तस्थाने मूषिकाम् इति पदं पूरयामः। येनां पुत्रीवत् पालितां मूषिकाम् उद्वः इति सम्पूर्णं वाक्यं भवति। मित्राणि, एतावता वयं 14 अभ्यासस्य प्रथमं भागं पठितवन्तः। अग्रिमे भागे पुनः मिलामः। धन्यवादः।